ओंकारो बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुदरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् वृषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराण सप्तम स्कंध द्वादश अध्याय ब्रह्मचर्य एवं वानप्रस्थ आश्रम नियम। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकाः। नारद उवाच ब्रह्मचारी गुरुकुले वसन्दान्तो गुरोर्हितम् आचरन् दासवन्नीचो गुरौ सुदृढसौहृदः। सायं प्रातरुपासित गुरुभग्न्यर्कसुरोत्तमान् उभे सन्धे च जतवाक् जपन् ब्रह्म समाहितः। छन्दस्य दीयत गुरोराहुतश्चेत् सुजन्त्रित उपक्रमे अवसाने च चरणौ शिरसा नमेत्। मेखलाजिनभासांसि जटादण्डकमण्डलून् बिभ्रूयादुपपवितं च दर्भपाणिर्जतोदितं। सायं प्रातश्चरैर्भक्ष्यं गुरवे तन्निवेदयत्। भुञ्जित यदनुज्ञातो नो चेदुपवसत् क्वचित्। सुशीलो मितभुग्दक्षः श्रद्धधानो जितेन्द्रिय यावत् अर्थं व्यवहरेत् स्त्रीषु स्त्रीनिर्जितेषु च। वर्जयेत् प्रमोदागाथा गृहस्थो बृहत्व्रतः। इन्द्रियाणि प्रमोथीनि हरन्त्यपि जतेर्मनः। केशप्रसानो नन्मदर्शन् अनाभ्यञ्जनादिकं गुरुस्त्रीभिः युवतिभिः कारयन्नात्मनो जुव। नन्नग्निः प्रमदा नाम घृतकुम्भसमः पुमान्
सुतामपि रहोजह्यात् अन्यदा यावदर्थकृत् कल्पयित्वा आत्मना यावत् आभासमिदमीश्वर द्वैतं तावन्न विरमेत् ततो ह्यस्य विपर्ययः एतत् सर्वं गृहस्थस्य समाम्नातं जतेरपि गुरुवृत्तिर्विकल्पेन गृहस्थस्य ऋतुगामिनः अञ्जनाभ्यञ्जनोन्मर्द श्रव्य लेखामिषं मधु स्रग्गन्धलेपालङ्कारान् त्यजेयुज्ये ध्रुवव्रतान् अञ्जन अभ्यञ्जनोन्मर्द स्रवलेखामिषं मधु स्रग्गन्धलेपालङ्कारान् त्यजेयुज्ये धृतव्रतात् उषित्यैवं गुरुकुले द्विजोधृत्या बबुध्य च त्रयीं साङ्गोपनिषदं यावदर्थं यथाबलं दत्त्वा परमनुज्ञातो गुरोः कामं यदीश्वर गृहं वनं वा प्रविशेत् प्रव्रजेत् तत्र वा वसेत् अग्नौ गुरावात्मानि च सर्वभूतेषु दोक्षजं भूतैः सुधामभै पश्येत् अप्रविष्टं प्रविष्टवत् एवं विधो ब्रह्मचारी वानप्रस्थो ज्योतिर्गृहे चरन् विदितविज्ञानः परं ब्रह्माधिगच्छति वानप्रस्थस्य वक्ष्यामि नियमान् मुनिसम्मतान् जानातिष्ठन् मुनिर्गच्छे दृशिलोकम्याञ्जसा न कृष्टपथ्यमस्मियात् अकृष्टं चाप्यकालतः अग्निपक्वमथाम्बवा अर्कपक्वमुदाहरेत् वर्णैश्चरुपुरोडासान् निर्विपेत् कालचोदितान् लब्धे नवे नवेन्माद्यो पुराणं तु परित्यजेत् अग्नर्थम् एव शरणं कुटजं वाद्रिकन्दरां श्रूयेत हिमवायुग्निर्वर्षाकात् पशात् स्वयं केशरोमनखश्मश्रु मलानि जटिलो ददत् कमण्डलो जिने दण्ड बोळकाळगिरि परिच्छदान् चरेत् वने द्वादशाब्दा नष्टो वा चतुरो मुनि द्वावेकं वा यथा बुद्धिर्विपद्येत कृच्छ्रतः यदा कल्पः स्वक्रियायां व्याधिभिर्जरयाथवा अन्वीक्षिक्यां वा विद्यायां कुर्यात् अनशनादिकम् आत्मन्यग्निं समारोप्य संन्यस्याहं ममात्मतां कारणेषु न्यसेत् सम्यक् सङ्घातं तु यथार्हतः खेखानि वायुनिःश्वासां तेजस्यु स्मरणमात्मवान् अप्स्वश्रुक् प्रेक्षपुह्यानि हितौ शेषं ततोद्भवम् वाचम् अग्नौ सवक्तव्याम् इन्द्रे शिल्पं करावपि पदानि गत्या वयसि रत्योपस्थं प्रजापतौ मृत्युपायुं विसर्गं च यथास्थानं विनिर्दिशेत् दिक्षु श्रोत्रं सनादेन स्पर्शमध्यात्मनि त्वचम् रूपाणि चक्षुषा राजन् ज्योतिष्यभिनिवेशयेत् अप्सु प्रचतसा जिह्वां घ्रयैर्घ्राणं क्षितो न्यसेत् मनोरथैश्चन्द्रे बुद्धिं बोधैकवो परे कर्मण्यध्यात्मना रुद्रे यदहं ममता क्रिया सत्त्वेन चित्तं क्षेत्रज्ञे गुणैर्वैकारिकं परे अप्लोक्षिति ममो ज्योतिष्यदोदायो नवस्यमं कुटस्थे तच्च महति तदव्यक्ते अक्षरे च तत् इति अक्षरतयात्मानं चिन्मात्रम् अवशेषितं ज्ञात्वा वयोऽथ विरमेत् दग्धयोनिरिवानलः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां
सप्तमस्कन्धे युधिष्ठिरनारदसंवादे सदाचारनिर्णयनामो द्वादशोऽध्यायः। भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धं अशुद्धं वा मम दोषः न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।